शिक्षा शास्त्रस्य इयं मनीषी वर्तते महोदया सर्वदा स्मित वदना भवति छात्र वत्सला वर्तते छात्रै साकं सर्वदा विषयेषु चर्चां कुर्वती भवति अतः एताभ्यः महोदयाभ्यः भूयो भूयः स्वागतं व्याहरामि अस्माकं परम्पराम् अनुसृत्य अद्यतनीय सत्रस्य अध्यक्ष पदम अलंकर्तुम् अहम् अनुरुन्धे साहित्य विभागस्य विभागाध्यक्षचरा आचार्य स्नेहलता शर्मवर्या ताः अनुरुन्धन्ते कृपया आगत्य मञ्चम् एत्य स्थानम् अलंकुर्वन्तु अत्रापि स्थातुं शक्यते भवत्या इच्छा अस्मिन्नेव कार्यक्रमे अस्माकं आचार्याः अपि वर्तन्ते मैडम अत्र सर्वेपि आचार्याः वर्तन्ते पुनः विद्यावारिधे छात्राः अपि वर्तन्ते आचार्य परंपरायां अस्माकं सर्वतः प्राक् दिवाकर मिश्रवर्याः वर्तन्ते इति महान्तः वैयाकरणाः मनोवैज्ञानिकाः शिक्षा शास्त्रे कृतभूरि परिश्रमाः इमे राजन्ते एतेषां क्रियाकौशलं दर्शं दर्शं नितरां वयं मोदामहे एतेषां पार्श्वे वर्तन्ते अस्माकं वेदमूर्तयः वेदो हि अखिलो धर्ममूलं धर्मस्य मूलपुरुषाः मूलभूताः आचार्याः इमे इत्येषां वाक्यं वेदवाक्यमस्ति एतादृशाः इति वर्तन्ते अमीषां यूट्यूब् मध्ये बहवः वीडियोज् वर्तन्ते वेदे पुनः ब्राह्मणग्रन्थेषु उपनिषत्सु गीतासु गीतायाम् एतेषां तत्र योगदानं वर्तते अतः एतादृशाः अस्माकम् आचार्याः शम्भुकुमार झावर्याः संस्कृत विश्वविद्यालयस्य कार्यपरिषत् सदस्याः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः जयपुरस्थाः महान्तः ज्योतिषशास्त्रज्ञाः आचार्याः श्रीमन्तः कैलाशचन्द्रवर्याः अस्माकं युवानः गर्वभूताः आचार्याः शिक्षा शास्त्रस्य पार्श्वे एव अस्माकम् एतेषां तत्र विभागः वर्तते एतादृश अस्माकं कौशलेन्द्रदासवर्याः वस्तुतः एते महेश शर्मवर्याः वर्तन्ते एतेषां दर्शनस्य पुनः योगस्य दायित्वमस्ति अतः एते अपि अत्र स्वागतार्हाः वर्तन्ते डाक्टर् महेश शर्मवर्याः अस्माकम् इतरेपि बहवः छात्राः अध्यापकाः वर्तन्ते सर्वेभ्यः अत्र अस्मिन् सत्रे स्वागतं व्यारित्य अहम् औपचारिकं स्वागतं कर्तुं डाक्टर् शशिकुमार शर्म महोदयं निवेदयामि माल्यार्पणार्थं खुशबू डाक्टर् खुशबू महोदयापि वर्तते इयं तत्र तिरुपतिस्था एव वर्तते तत्रैव अधीतवती खुशबू अत्रैव एषा व्याकरणविभागे कार्यं कुर्वती अस्ति अद्यतनीय कार्यक्रमे एषा स्वागतं करोति अध्यक्षमहोदयानां मैडम भवतीनां स्वागतं तु भवितुं नार्हति आन्लैन् द्वारा अतः वचोभिः स्वागतार्थम् अहम् अनुरुन्धे अस्माकं शशिकुमार शर्म महोदयम् एते संयोजकाः वर्तन्ते कार्यकुशलाः वर्तन्ते एतेषां कार्ये महद् योगदानमस्ति गतेभ्यः मन्ये मासेभ्यः मासात् एते कार्यरताः वर्तन्ते अतः अहम् एतान् अनुरुन्धे यत् महोदयानां स्वागतं करोतु इति केन्द्रीयसंस्कृतविश्वविद्यालये जगद्गुरुरमणाचार्य राजस्थान संस्कृतविश्वविद्यालयौ संयुक्ततत्त्वावधाने समायोज्यमानः संकाय विकास कार्यक्रमे अस्मिन्
भवतां समेषां हार्दिकं स्वागतं व्याहरामि। अस्य सत्रस्य विशिष्टवक्त्री प्रोफेसर के कादम्बिनी महाभागाः। अस्य सत्रस्य अध्यक्षाः डॉक्टर श्रीलता शर्मा महोदयाः। मंचसंचालकाः डॉक्टर कुलदीप सिंह पालावत महोदयाः। कार्यपरिषद सदस्याः डॉक्टर कैलाशचंद शर्मा महोदयाः। दर्शन विभागाध्यक्षाः योग विभागाध्यक्षाश्च डॉक्टर कौशलेन्द्र दास महाभागाः। वेद विभागस्य आचार्याः शंभुकुमार झा महोदयाः। शिक्षा विभागस्य आचार्याः डॉक्टर दिवाकर मिश्र महोदयाः। प्रयाम से छोटे छात्राश्च। आज के जो विशिष्ट वक्त्री हैं प्रोफेसर के कादम्बिनी जी, उनका छोटा सा परिचय मैं आपके सामने उपस्थापित करना चाहता हूँ। प्रोफेसर के कादम्बिनी जी ने अभी बादरायण व्यास सम्मान प्राप्त किया है, राष्ट्रपति अवार्डी है आप, और आपने जो शिक्षा ग्रहण की है वो कंप्यूटर, एनएलपी और व्याकरण, इन तीनों को मिलाकर के इन्होंने जो शोध परक कार्य और अपनी जितनी भी शिक्षा से है, अभी शिक्षा विभाग में कार्यरत हैं, प्रोफेसर हैं, उनके बारे में बताना चाहता हूँ कि 2008 से 2019 तक अभी वर्तमान में राष्ट्रीय संस्कृत विश्वविद्यालय में तिरुपति में ये शिक्षा विभाग में कार्यरत हैं। 21 वर्ष का इनका अपना टीचिंग एक्सपीरियंस है और अनुभव अनुसंधान का अनुभव 11 साल का है। ये बीओम की सदस्य हैं, बीओएम की और बीओएस की भी सदस्य हैं, डीआरसी की भी सदस्य रही हैं। इन्होंने 5 बुक एडिट किए हैं और 20 से ज़्यादा शोध आलेख प्रस्तुत किए हैं सेमिनार्स में इत्यादि में, और कई सेमिनार्स में चेयरपर्सन के रूप में रही हैं आप, बोर्ड ऑफ मेंबर्स भी रही हैं, और 2017 में बादरायण व्यास सम्मान प्राप्त किया है। छोटा सा परिचय मैं अपनी तरफ से भी देना चाहता हूं मैडम का, कि मैंने जो देखा है आपको कि आपका संस्कृत व्याकरण से, कंप्यूटर से और एनएलपी से तो बहुत आपने कार्य किया है, लेकिन जो है सबसे बड़ा वो मैंने देखा है ये स्वर साम्राज्ञ है। ये संगीत की भी कला में निपुण है और संगीत के साथ साथ मैंने आज तक कभी भी किसी संगीतज्ञ को डांसर नहीं देखा, बट आप में दोनों प्रतिभाएं हैं, संगीत की भी है और नृत्य की भी है। जब तिरुपति में रहा तो आपसे ही प्रेरणा प्राप्त करके मैंने भी डांस के लिए अप्लाई किया और भरतनाट्यम आपके ही कहे अनुसार मैंने भरतनाट्यम ज्वाइन किया। यह सब आपके ही आशीर्वाद का प्रतिफल है। और इसके अतिरिक्त परिचय है, आप प्रोफेसर के रामकृष्ण आचार्य जी की पुत्री हैं, हमारे जो पूर्व कुलपति प्रोफेसर के रामकृष्ण आचार्य जी की पुत्री हैं। रामकृष्ण आचार्य जी के बारे में तो मैं क्या बोल सकता हूँ, वो तो मेरे लिए भगवान हैं, गॉड हैं, क्योंकि आज यदि उन्होंने मुझे इतना प्यार दिया और इतना स्नेह दिया कि आज मैं इस कुर्सी पर बैठा हूँ, नहीं तो शायद मैं यहाँ नहीं होता। आज उनकी वजह से ही मैं यहाँ पर हूँ और आपका जो स्नेह मुझे मिला वो मेरे लिए अत्यंत वो है। पीएचडी के अंदर जब मैं पीएचडी कर रहा था तब भी आपका मार्गदर्शन भी मुझे मिला और पीएचडी के अंतर्गत कई जो समस्या आई उसमें भी आपने मेरा मार्गदर्शन किया, इसके लिए मैं कोटि से आपका धन्यवाद और आभार व्यक्त करता हूँ। और इस सत्र में आपको मैंने एक छोटा सा रिक्वेस्ट किया, एक छोटी सी प्रार्थना की, उसको आपने अंगीकार करते हुए और मुझे एक आशीर्वादात्मक, मुझे ही नहीं हम सबको एक आशीर्वादात्मक
व्याख्यान प्रदान करने की एक अनुमति दी, इसके लिए भी मैं आपका कोटि से आभार व्यक्त करता हूँ। थैंक यू सो मच मैम, सादरम प्रणाम। भावपूर्वकम स्वागतम अत्र उपस्थापितम आचार्य शशि कुमार शर्मा महोदयेन। वस्तुतः महोदयायाः स्वभाव ईदृशः वर्तते, सर्वदा अध्ययनरता भवति, शास्त्रेषु सर्वदा प्रीतिं दर्शयन्ति, छात्रान् प्रीणन्ति, गांभीर्यं वर्तते महोदयायाः। वस्तुतः इयं परंपरा वर्तते, परंपरया अधीतवती, ज्ञानं प्राप्तवती, अधिगतवती। वस्तुतः अद्य वयं धन्यतां अनुभवामः, वयं धन्याः यत् संस्कृतज्ञा पुनः तंत्रज्ञा उभयोः मिश्रणं अति दुर्लभं वर्तते। तंत्रशास्त्रस्य ज्ञात्री वर्तते, पुनः संस्कृतस्य विशेष रूपेण शिक्षाशास्त्रस्य, यद्यपि शिक्षाशास्त्रं सर्वशास्त्र विस्मारकं वर्तते, तथापि शिक्षाशास्त्रे पुनः व्याकरणशास्त्रे महोदयायाः प्रौढी वर्तते। अहं साक्षात् एताभ्यः प्रणिपत्य निवेदयामि व्याख्यानार्थं महोदयाः निवेद्यन्ते, आचार्याः के कादम्बिनीवर्याः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्यां उपस्थिताः ज्येष्ठाः आचार्याः एवं आयोजकाः शोधच्छात्राः, इदमिदानीं ज्ञातमस्ति अस्माकमपि छात्राः तत्र उपस्थिताः सन्ति इति, तर्हि सर्वेषां कृते मम नमस्काराः। महदिदं सौभाग्यं मम यत् अद्य भवद्भिः सह अहं तत्र सभायाम् उपस्थिता अस्मि इति। वस्तुतः साक्षादेव तत्र अहं भवेयं, परं कारणान्तरैः आन्लैन् द्वारा मया आगन्तव्यम् आपतितम्। अतः एतादृशम् अवसरं कल्पितवन्तः भवद्भिः सह पुनरेकवारं मेलनं, यतः बहुपूर्वं यदा मम पितृचरणाः तत्र कार्यं कुर्वन्तः आसन् तस्मिन् समये सः विद्यालयः विश्वविद्यालयः दृष्टः आसीत्। पुनरपि बहुवारम् आगन्तुं प्रयासः कृतः, तथापि आगन्तुम् अशक्ताः। तर्हि अमुम् अवसरं मम कृते दत्तः अस्ति येन पुनः तत्र भवद्भिः सह मेलनम् इति, तदर्थं मम कृतज्ञताः अहम् आदौ विनिवेदयामि। तर्हि मया आरम्भः कर्तुं शक्यते। एकसप्ताहं यावत् तत्र वैद्युतीय अधिगम ई लर्निङ्ग् मूक्स् विषये तत्र चर्चा प्रचलति। मयापि तादृशः एव विषयः स्वीकृतः अस्ति, यावत् मया अवगतं तावत् मया तत्र प्रतिपादयितुम् इष्यते। अतः ई लर्निङ्ग्, अनन्तरम् इन्स्ट्रक्षनल् डिज़ैन्स् फार् ई लर्निङ्ग् इति अमुं विषयम् अधिकृत्य यथामति तत्र प्रस्तोष्यामि। हा, ई लर्निङ्ग् इति वयं कथयामः, सम्प्रति यदा कोरोना कालः आसीत् तस्मिन् समये सर्वैरपि तस्यैव आश्रयः स्वीकरणीयः आसीत्। सर्वे वयम् अभ्यस्ताः फार् ई लर्निङ्ग्। संस्कृते यदि वयं तस्य अनुवादं कुर्मः, वैद्युतीय अधिगमः इति वक्तुं शक्नुमः, साक्षात् अनुवादः। वस्तुतः वैद्युतीय अधिगमः नाम कः इति अस्माभिः आदौ ज्ञातव्यम्। वैद्युतीय उपकरणैः अन्तर्जालप्रविधीनां सहायेन अधिगमे विकाससम्पादनार्थं भिन्नप्रकारक
बोधन उपकरणानां प्रयोगः एव वैद्युतीयाधिगमः इति उच्यते। तर्हि अत्र वयम् अस्य प्रयोगः अधिगमसम्पादनार्थमेव कुर्मः, यथा सामान्यकक्षायां वयं प्रयोगं कुर्मः तथैव वैद्युतीय अधिगमे अपि वयम् अवबोधनार्थं यः अधिग ये अधिगन्तारः भवन्ति तेषाम् अवबोधनार्थमेव वयं प्रयासं कुर्मः। परं प्रक्रिया भिन्ना भवति, साक्षात् प्रत्यक्षकक्षायां साक्षादेव प्रयोगः अस्माभिः क्रियते, इन्टराक्षन् अन्तःक्रिया अस्माभिः क्रियते, परं तु आन्लैन् अथवा ई लर्निङ्ग् मध्ये वयम् अन्तर्जालस्य माध्यमेन एव बोधन उपकरणानां प्रयोगं कृत्वा अधिगमस्य विकासं सम्पादयितुं शक्नुमः। तर्हि वैद्युतीय अधिगमस्य उपयोगः कः इति अस्माभिः ज्ञातव्यः अस्ति। अस्माभिः यत् यस्य अधिगमः क्रियते तस्य लाभः कः इति वैद्युतीय अधिगमेन वयं ज्ञातुं शक्नुमः इति एकः उपयोगः। एवमेव अनुभवपूर्वक अधिगमसम्पादनार्थम् उपकरोति वैद्युतीय अधिगमः। एवं समस्यापरिष्कारः प्रधानं तत्त्वं तु इदमेव भवति फार् ई लर्निङ्ग्, प्राब्लम् साल्विङ्ग् इति उच्यते। कस्यापि समस्यायाः परिष्कारः कथं भवितुमर्हति इत्यत्र अत्यन्तम् उपयुक्तं भवति ई लर्निङ्ग्, वैद्युतीय अधिगमः। तत्रापि समस्यायाः परिष्कारः यः प्राप्यते तस्य उपयोगः साक्षात् कुत्रापि दृश्यते चेत् इतोपि तस्य प्रभावः अधिकः भवति। एवं यत्र निर्दिष्टं स्थानं न भवति, निर्दिष्टसमयः न भवति अधिगमार्थं, तादृशसन्दर्भेषु वैद्युतीय अधिगमस्य उपयोगः अधिकः भवति। नाम ये अधिगन्तारः, अतः कक्षायां तु वयं छात्राः इति कथयामः, परम् ई लर्निङ्ग् इत्यत्र अथवा वैद्युतीय अधिगमः इत्यत्र अधिगन्तारः छात्राणां तु किञ्चित् वयः निर्दिष्टः भवति, अत्र तु तथा नास्ति, यः कोऽपि अधिगन्तुं शक्नोति, अतः अधिगन्तारः इति वयं प्रयोक्तुं शक्नुमः। अतः निर्दिष्टसमये निर्दिष्टस्थाने अध्ययनं ये कर्तुं न शक्नुवन्ति तेषां कृते स्वसमयम् अनुसृत्य स्वस्थाने स्वगतिम् अनुसृत्य स्ववेगम् अनुसृत्य अध्ययनं ये कर्तुम् इच्छन्ति तेषां कृते ई लर्निङ्ग् अत्यन्तम् उपयोगाय भवति। तर्हि इदम् ई लर्निङ्ग् अथवा अयं वैद्युतीय अधिगमः ये अध्येतार ये अधिगन्तारः भिन्नभिन्नस्थानेषु भवन्ति, जोग्रफिकल्लि डिस्पर्स्ड् इति उच्यते, एवं समानसमये सर्वे पठितुं न शक्नुवन्ति, निर्दिष्टसमये पठितुं न शक्नुवन्ति यथा उक्तमस्ति, एवमेव कस्मिन्नपि वृत्तौ भवन्ति अधिगमम् अपि इच्छन्ति, तादृशानां कृते अपि अत्यन्तम् उपयुक्तं भवति। ते तेषां स्वकीयं कार्यमपि कर्तुं शक्नुवन्ति, स्वकीयवृत्तिम् अपि कर्तुं शक्नुवन्ति, तेन सह स्वनिर्दिष्टसमये स्वसमये स्वस्थाने स्थित्वा स्वकीयसमये अधिगममपि प्राप्तुं एवं वैदेशिकभाषां ये अधिगन्तुम् इच्छन्ति अथवा वैदेशिकाः अधिगन्तारः ये येषां तत्र समय अस्माकं विदेशछात्राणां च समये वैविध्यता भवति, अस्माकं समयः तेषां समयः समानः न भवति, तस्मिन् समये सम्प्रेषणं करणीयं चेत् वैद्युतीय अधिगमः अत्यन्तम् उपयुक्तं भवति, ते छात्राः तेषां समयम् अनुसृत्य तत्र सम्पर्कं कर्तुं शक्नुवन्ति थ्रू सिङ्क्रनस् एण्ड् आर् असिङ्क्रनस् लर्निङ्ग्। एवं
येषां जनानाम् अथवा ये अधिगन्तारः कुत्रचित् प्रान्तेषु बद्धाः भवन्ति, नाम तेषां ततः बहिरागमनं निषिद्धं भवति, कुत्रचित् इतस्ततः गन्तुं न शक्नुवन्ति, तेषां कृते अपि इदम् अत्यन्तम् उपकृतं भवति। एकवारं वैद्युतीय अधिगमद्वारा यः विषयः निर्मितः भवति, यत् कण्टेण्ट् अस्माभिः प्रिपेर् क्रियते, मम ध्वनिः स्पष्टं नास्ति, मम ध्वनिः श्रूयते इति अहं चिन्तयामि। अधुना श्रूयते? हेलो,
हेलो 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 अब सुनाई दे रहा है हेलो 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 हाँ शशि हाँ मैं बोल रही हूँ हेलो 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 आ रही है इदानीं श्रूयते अधुना श्रूयते खलु श्रूयते मैम श्रूयते तर्हि ये अधिगन्तारः कार्यं कुर्वन्तः भवन्ति भिन्नवृत्तिषु भवन्ति ये अधिगन्तुम् इच्छन्ति तेषां कृते अत्यन्तम् उपयुक्तं भवति ई लर्निङ्ग् एवमेव ये तत्र निषिद्धप्रान्तेषु नाम येषां स्वप्रान्ततः बहिरागमनं निषिद्धं भवति तादृश अधिगन्तारः अपि ई अधिगमद्वारा वैद्युतीय अधिगमद्वारा लाभं प्राप्तुं शक्नुवन्ति वैद्युतीय अधिगमः तस्य गुणवत्ता केषुचित् अंशेषु आधारितः भवति यथा तस्य विषयचयनं वयम् अधिगमार्थं किञ्चित् विषयस्य चयनं कुर्मः तथा अधिगमस्य निर्माणार्थं यथा छात्राः अधिगच्छन्ति तदर्थं कोर्स् मटीरियल् अस्माभिः निर्माणं करणीयं भवति तर्हि तस्य गुणवत्ता नाम कण्टेण्ट् यत् भवति तद् छात्रकेन्द्रितं भवेत् सः विषयः छात्रकेन्द्रितः भवति चेत् अधिगमः सरलतया भवितुमर्हति तेन वैद्युतीय अधिगमे अपि गुणवत्ता भवितुमर्हति एवमेव विषयस्य विभागः करणीयः पूर्णविषयः एकवारमेव वयं दातुं न शक्नुमः तथा वयम् औपचारिककक्ष्यासु अपि पाठस्य विभागं कृत्वा पाठयामः तद्वदेव अत्रापि कोर्स् कण्टेण्ट् यत् भवति तस्य लघु लघु अंशेषु विभागं कृत्वा अस्माभिः दातव्यं भवति सः एकः अंशः तस्य गुणवत्तानिर्धारणे स्वीकरणीयः भवति एवमेव प्रत्यक्षकक्षायां यथा छात्रैः सह अन्तःक्रिया भवति तद्वद् अत्रापि अन्तःक्रिया आधारित अधिगमः अपि भवितुमर्हति
अतः यः विषयः अस्ति तत्र अधिगन्तॄणां इङ्गेज्मेण्ट् समावेशः यथा स्यात् तथा तत्र विषयस्य प्रस्तावः भवेत् तदपि तेनापि तत्र गुणवत्तापूर्वक अधिगमः भवितुमर्हति एवमेव यदा वयं वैद्युतीय अधिगमः इति स्वीकुर्मः तर्हि सः अधिगमः सामूहिकः अपि भवितुमर्हति वैयक्तिकः अपि भवितुमर्हति अतः द्विधा अपि तस्य प्रयोगः भवितुमर्हति यद्यपि सामूहिकः अस्ति तथापि सर्वेषाम् अधिगन्तॄणां समानसमये अधिगमः भवितुम् अर्हति इत्यपि वयम् अस्माभिः स्वीकर्तुं न शक्यते अतः तेषां स्वगतिम् अनुसृत्य स्वस्मिन् समये ते अधिगन्तुं शक्नुवन्ति तत्रापि अयमपि अंशः स्वीकरणीयः भवति वैद्युतीय अधिगमस्य गुणवत्ता निर्धारणे एवम् अनेन वैद्युतीय अधिगमेन ज्ञानं तु प्राप्तुं शक्नुमः एव ज्ञानस्य अधिगमः भवत्येव तेन सह कौशलानामपि प्राप्तिः भवितुमर्हति यथा कॉग्निटिव स्किल्स् तत्र ज्ञानात्मकपक्षे अप्लिकेशन् इति अप्लैङ्ग् इति एकम् उद्देश्यं भवति एकं लक्ष्यं भवति तत्र यद् ज्ञानम् अस्माभिः प्राप्यते तस्य प्रयोगः इति तत्र स्वीक्रियते अतः तादृश अप्लिकेशन् स्किल्स् एवम् इण्टर्पर्सनल् स्किल्स् परस्परसम्बन्धस्थापनार्थं यानि कौशलानि अपेक्ष्यन्ते तादृशकौशलानि एवं सैकोमोटर् स्किल्स् मनोगत्यात्मककौशलानि यत्र मनोशारीरिक अंशानाम् अथवा अवयवानां प्रयोगं कृत्वा वयं कौशलानां प्राप्तिं कुर्मः यथा यानचालनं क्रीडाः इत्यादि अनन्तरं एतादृश भिन्नकौशलानां प्राप्तिः अस्माभिः वैद्युतीय अधिगमद्वारा प्राप्तुं शक्यते वैद्युतीय अधिगमः सामान्यतया एवं प्रकारेण भवितुमर्हति एतादृशप्रकाराः तत्र भवितुमर्हन्ति यथा सिम्पल् लर्निङ्ग् सामान्य अधिगमः यत्र अस्माभिः PPTs अथवा PDFs अथवा वर्ड् फैल्स् इत्यादि उपयोगं कृत्वा केवलं वयं दृष्ट्वा अध्ययनं कुर्मः नाम अधिगन्तारः विषयं पठन्ति अवगच्छन्ति अधिगच्छन्ति इति तादृशापि प्रकारः ई लर्निङ्ग् मध्ये भवति एवम् इण्टराक्टिव् लर्निङ्ग् रिसोर्सस् यत्र अस्माभिः अन्तःक्रिया अपि कारयितुं शक्यते तादृश वैद्युतीय अधिगमप्रकारः अपि भवति यथा क्विज् अस्माभिः क्विज् तत्र प्रयोगं कर्तुं शक्यते यत्र प्रश्नः आगच्छति उत्तरम् अधिगन्ता ददाति पुनः तत् सम्यक् अस्ति नास्ति इति पुनः ततः आगच्छति एवम् इण्टराक्टिव् अपि भवितुमर्हति क्वशन् अण्ड् आन्सर्स् फीड्बेक् इति एतत् सर्वमपि इण्टराक्टिव् लर्निङ्ग् स्ट्राटजि इति वयं वक्तुं शक्नुमः तत्र अन्तर्भवति एवं कोलाबरेटिव् लर्निङ्ग् परस्परं सहभागिभिः सह चर्चां कृत्वा समवयस्कैः सह अथवा सह अध्यायिभिः सह चर्चां कृत्वा नालेज् शेरिङ्ग् इति उच्यते ज्ञानस्य परस्परं विनिमयं कृत्वा अपि तत्र अधिगमः भवितुमर्हति दट् इस् काल्ड् कोलाबरेटिव् लर्निङ्ग् एवं सोशियल् इण्टराक्षन्स् अपि तत्र भवितुमर्हन्ति यथा ई ट्यूटरिङ्ग् ई कोचिङ्ग् ई मीटिङ्ग् एवम् इत्यादिभिः ई मेण्टरिङ्ग् इत्यादिभिः तत्र अपि अधिगमः भवितुमर्हति वैद्युतीय अधिगमः तर्हि इदं प्रायः ई ट्यूटरिङ्ग् वा ई कोचिङ्ग् वा ई मेण्टरिङ्ग् इति वैयक्तिकं भवितुमर्हति 1-to-1 इति वयं कथयामः वक्तुं शक्नुमः तत्र
अस्माकं टार्गेट् ग्रूप् यद् भवति तदनुसृत्य अस्माभिः निर्णयः करणीयः, तर्हि कीदृश ई अधिगमप्रकारः अस्माभिः चेतव्यः इति। तर्हि ट्यूटरिङ्ग् तु जानीमः एव, यत्र विशिष्य अधिगन्तुः कृते विशिष्टसहायता अथवा विशिष्टम् अवबोधनं यत्र कारणीयं भवति, दट् इस् काल्ड् ट्यूशन् इति वयं कथयामः, दट् इस् ट्यूटरिङ्ग्। एण्ड् कोचिङ्ग् नाम कस्यापि कौशलस्य विकासार्थं तस्य कृते अवधानं दद्मः, एकस्य अधिगन्ता यः भवति तस्य कृते अवधानं दद्मः, तस्य कृते तस्य कौशलप्राप्त्यर्थं विशिष्टं अधिगमपरिस्थितिं कल्पयामः, तर्हि दट् इस् काल्ड् कोचिङ्ग्। एण्ड् मेण्टरिङ्ग् इदं तु दीर्घकालिकं भवति, यत्र अधिगन्तुः भाविविकासार्थम् एवमेव यः यद् ज्ञानम् अथवा यत् कौशलं प्राप्तमस्ति तस्य वास्तविकजीवने अथवा वास्तविकवृत्तौ तस्य प्रयोगार्थं तस्य मेण्टरिङ्ग् अपि वयं कर्तुं शक्नुमः। अतः एतादृशः अपि ई वैद्यकीय अधिगमे भवितुमर्हति, एवम् आन्लैन् डिस्कशन्स् इत्यादि अपि भवितुमर्हन्ति। अनन्तरं वेबिनार्स्, वर्चुवल् क्लास्रूम्स्, यथा सम्प्रति वर्चुवल् क्लास्रूम् इति मया वक्तुं शक्यते कदाचित्, इण्टराक्टिव् आक्टिविटीस् यथा क्वशन् अण्ड् आन्सर्स् भवन्ति, पोल्स् भवन्ति, क्विज़स् भवन्ति, अनन्तरं सामूहिकक्रिया भवति इति, दट् इस् काल्ड् वर्चुवल् क्लास्रूम्। एवं वेबिनार् यत्र पवर् पायिण्ट्स्, आडियोस्, वीडियोस् इत्यादि उपयोगं कृत्वा इन्स्ट्रक्टर् अर्थात् शिक्षकः इति वक्तुं न शक्यते, अनुदेशकः इति वयं वक्तुं शक्नुमः, सः एवं सर्वमपि प्रयोगं कर्तुं शक्नोति। इट्स् इस् एव्रिथिङ्ग् इस् पासिबल् इन् ई लर्निङ्ग्। अनन्तरं ई लर्निङ्ग् कण्टेण्ट् यत् भवति, विषयः यः भवति, तस्य अधिगमः यथा मया पूर्वमेव उक्तं, स्वस्थाने स्वगत्या अधिगमः यथा भवेत् तथा निर्माणं करणीयं भवति। तर्हि तत्र तदर्थं किञ्चित् तस्य निर्माणक्रमः क्रमे केचन सोपानानि सन्ति, कानिचन सोपानानि सन्ति, तस्य अनुसरणम् अस्माभिः करणीयं भवति यदा वयम् ई कण्टेण्ट् निर्माणं कुर्मः। तत्र भवति आदौ इन्ट्रोडक्षन्, किञ्चित् परिचयः विषयस्य, अनन्तरं कोर् कण्टेण्ट् प्रधानविषयः, अनन्तरं सम्मरि तस्य सारांशः इति प्रधानविषयाः। तत्सम्बद्ध एडिशनल् रिसोर्सस् अतिरिक्तसम्बद्धग्रन्थाः अथवा श्रोतांसि अपि अस्माभिः दर्शनीयमस्ति, एवं तत्सम्बद्धं मूल्याङ्कनमपि करणीयम्, अतः परीक्षाः अपि अस्माभिः चालनीयाः। तर्हि एतत् सर्वं मिलित्वा ई कण्टेण्ट् अथवा ई लर्निङ्ग् मटीरियल् इति वयं कथयामः, यत्र विषयसम्बद्धपरिचयः, वास्तविकविषयः, वस्तुतः विषयः, एवं तस्य सारांशः, अनन्तरं तत्सम्बद्धग्रन्थाः, सन्दर्भग्रन्थाः, रेफरेन्सस्, अनन्तरं टेस्ट्, परीक्षा, एतत् सर्वं मिलित्वा ई कण्टेण्ट् इति वयं वक्तुं शक्नुमः, अथवा ई लर्निङ्ग् निमित्तं यद् कण्टेण्ट् निर्माणं करणीयमस्ति तस्य प्रक्रिया इति वयं वक्तुं शक्नुमः। एवम् ई लर्निङ्ग् वैद्यकीय अधिगमः द्विधा भवितुमर्हति, सिङ्क्रनस् अण्ड् असिङ्क्रनस्, समकालीनम् असमकालीनम् अथवा भिन्नकालीनं यथा कथं। तत्र समकालीनं नाम यथा इदानीम् अहमपि अत्रैव अस्मि, भवन्तः अपि अत्रैव सन्ति, इदं समकालीनम् इति वक्तुं शक्नुमः, दिस् इस् सिङ्क्रनस्। तर्हि तस्मिन् निर्दिष्टे समये सर्वेषाम् अन्तर्जालमाध्यमेन मेलनं, समानसमये उपस्थितिः, सिङ्क्रनस् लर्निङ्ग्, ई लर्निङ्ग् इति उच्यते। असिङ्क्रनस् नाम भिन्नकालेषु स्वस्वसमयमनुसृत्य, विषयः तु निर्दिष्टः तत्र स्थापितः भवति,
तस्य अधिगमः अहं मम समयम् अनुसृत्य पठितुं शक्नो अधिगन्तुं शक्नोमि, अन्यः स्वस्य समयम् अनुसृत्य अधिगन्तुं शक्नोति, तर्हि तादृशापि सन्दर्भः भवितुम् अर्हति इ लर्निङ्ग् मध्ये, दट् इस् असिङ्क्रनस् इ लर्निङ्ग् इति वयं कथयामः। तर्हि उभयथापि इ लर्निङ्ग् भवितुम् अर्हति, वेदर् इट् केन् बि सिङ्क्रनस् आर् असिङ्क्रनस्। इतोपि एकः प्रकारः अस्ति ब्लेण्डेड् इति, मिश्रितम् इति वयं कथयामः, यत्र आन्लैन् आफ्लैन् उभयमपि भवितुम् अर्हति। पूर्वम् आन्लैन् मध्ये मेटीरियल् यच्छन्ति, तस्य अध्ययनं करणीयमस्ति, अनन्तरं प्रत्यक्षकक्षायां तस्मिन् तस्य विषयस्य उपरि चर्चादिकं कारयितुं शक्यते, येन पठितस्य विषयस्य पूर्णतया अवगमनं जातं न वा इति तत्र चर्चा मध्ये अस्माभिः ज्ञातुं शक्यते। तर्हि एतादृशम् अपि एतादृशः अपि वैद्युतीय अधिगमः प्रकारः अस्माभिः प्रयोक्तुं शक्यते। यदा उत्तमवैद्युतीय अधिगमस्य निर्माणं करणीयं भवति, तर्हि तदर्थं किञ्चित् अनुभवः अथवा किञ्चित् प्रावीण्यं तु अपेक्षते एव। तर्हि तदर्थं किं किम् अपेक्षते इति अधुना वयं ज्ञातुं शक्नुमः। उत्तम डिज़ैन्, डिज़ैन् नाम अस्माभिः शिक्षाक्षेत्रे शिक्षाशास्त्रे उच्यते अनुदेशनरचना इति, अनुदेशनसंरचना इति, इन्स्ट्रक्षनल् डिज़ैन् इति वयं कथयामः। तत्र तस्य निर्माणार्थं केचन पञ्चसोपानानि अस्माभिः अनुसर्तव्यानि भवन्ति, टु प्रिपेर् अ गुड् ई कण्टेण्ट् आर् ई गुड् इन्स्ट्रक्षनल् डिज़ैन् फार् ई कण्टेण्ट्। तर्हि तत्र प्रथमं सोपानं भवति विश्लेषणम्, अस्य विश्लेषणं करणीयं। वस्तुतः वैद्युतीय अधिगमः किम् उद्दिश्य आरब्धमस्ति, तेषाम् उद्देश्यानां प्राप्त्यर्थं कीदृशविषयः अपेक्ष्यते इति तत्र तस्य विश्लेषणम् आदौ करणीयं भवति। अस्य पाठ्यक्रमस्य उद्देश्यं कस्यापि भागस्य पूर्त्यर्थमस्ति वा अथवा नूतनज्ञानप्राप्त्यर्थमस्ति वा, अस्य पाठ्यक्रमस्य उद्देश्यानि कानि, लक्ष्यानि कानि, अस्य अंशस्य उद्देश्यानि कानि इति निर्धारणीयम्। एवं वट् इस् द टार्गेट् ग्रूप्, अस्य अधिगन्तारः कीदृशाः भवन्ति, वेदर् दे आर् अडल्ट्स् आर् कुत्रापि कार्यरताः उद्योगिनः, तेषां पृष्ठभूमिः अथवा पूर्वज्ञानम् इति वयं कथयामः शिक्षाशास्त्रे, तत् पूर्वज्ञानं किं, तस्य आधारः कः, कस्य आधारेण अग्रे एतत् अधिगन्तुं ते आगच्छन्ति, अस्य अधिगमार्थं सिद्धाः भवन्ति इत्यपि अस्माभिः ज्ञातव्यमस्ति। एवम् एतेषाम् आधारेण अस्माभिः पाठ्यक्रमः निर्दिष्टव्यः भवति। द्वितीयं प्रथमं सोपानं तु अनालिसिस्, विश्लेषणमस्ति, द्वितीयमस्ति डिज़ैन्, रचना, संरचना। तर्हि तस्य संरचना तथा करणीया भवति, तदन्तर्गत अंशाः क्रमेण पठनीयाः वा अथवा अधिगन्तुः इच्छानुसारम् इतस्ततः अपि भवितुम् अर्हति वा, क्रमेण एकस्य अंशस्य अनन्तरं द्वितीयांशः, द्वितीयस्य अनन्तरं तृतीयांशः इति क्रमेण पठनीयं चेत् तदर्थं डिज़ैन् भिन्नं स्यात्, संरचना भिन्ना भवति। नास्ति ये विषयाः तथा अस्माभिः दीयन्ते, इट्स् लैक् ब्राञ्चिङ्ग्, यस्य कस्यापि येन केनापि आरम्भः कर्तुं शक्यते तत्र अधिगन्त्रा इति चिन्त्यते, तर्हि तस्य संरचना भिन्ना भवति। अतः तद् रेखीयं वा शाखीयं वा, संरचना कथं भवेत् इति आदौ निर्णयः करणीयः। तदर्थं डिज़ैन् यथा निर्णयः क्रियते, रेखीयं वा अथवा रेखाक्रमेण गच्छेत् वा अथवा यथेष्टं तस्य चयनं कर्तुं शक्यते वा,
इति तस्य आधारेण एव डिज़ैन् भवति, संरचना करणीया। अनन्तरं कण्टेण्ट् मध्ये विषये उक्तमस्ति क्रमशः विषयाः तत्र स्थापनीयाः। तर्हि प्रथम अंशे किं किं भवेत्, तस्य किम् उद्देश्यमस्ति, तत् कियत् पर्यन्तं भवेत्, कुतः आरम्भः, कियत् कुत्र समापनं, तस्य परीक्षणं कथं, तत्र छात्रस्य प्रतिपुष्टिः कथं दातव्यम् इति, कथं प्रतिपुष्टिः कथं दातव्या इति सर्वमपि आदौ तत्र, यथा वयं प्रश्नपत्रस्य ब्लू प्रिण्ट् कुर्मः, नीलपत्रम् इति कथयामः, तद्वद् अत्रापि एकं ब्लू प्रिण्ट् निर्माणम् आदौ करणीयं भवति। प्रथमं सोपानं किम्, अनन्तरं प्रथमविषयः कः, अनन्तरविषयः कः, अनन्तरविषयः कः, तत्र आरम्भः कुतः कियत्पर्यन्तम् इति सर्वमपि निर्दिष्टं भवेत्। तर्हि तत् ब्लू प्रिण्ट् आधारेण वयम् अग्रे तस्य इम्प्लिमेण्टेशन् कर्तुं शक्नुमः, डेवलप्मेण्ट्, तदनुसृत्य कण्टेण्ट् अस्माभिः डेवलप् कर्तुं शक्यते। अतः तृतीयं सोपानं भवति डेवलप्मेण्ट् आफ् द कण्टेण्ट्, विषयस्य विकासः नाम विषयस्य सज्जीकरणं। यथा ब्लू प्रिण्ट् अस्माभिः निर्मीयते तदनुसृत्य तस्य विषयस्य आरम्भः यत्र भवति ततः आरभ्य लघु लघु अंशेषु तस्य विभागं कृत्वा तस्य निर्माणं वयं कर्तुं शक्नुमः। तर्हि तत्र कण्टेण्ट् अस्माभिः रचनीयं स्यात् अथवा कुत्रचित् कुतः कुतश्चिदपि सङ्ग्रहणीयं स्यात्, चित्राणि, वीडियोस्, PPTs इति यत्किञ्चित् अपेक्ष्यते तत्सर्वमपि आदौ सङ्ग्रहणं करणीयम्। तर्हि डेवलप्मेण्ट् मध्ये प्रथमसोपानं भवति विषयस्य सङ्ग्रहणं, तदनन्तरं तस्य विषयस्य आयोजनं, क्रमेण उपस्थापनं, कुत्र किं PPT प्रदर्शनीयमस्ति, कुत्र किं वीडियो दर्शनीयमस्ति, कुत्र किम् आडियो तत्र प्रापणीयमस्ति इति तस्य सज्जीकरणं, व्यवस्थापनम् अस्माभिः करणीयं भवति। अनन्तरम् एतत् सर्वं सज्जीकृत्य अधिगन्तुः कृते अस्य प्राप्तिः यथा स्यात् तथा अपि करणीयमस्ति, सः अंशः तृतीयः अंशः। एवं विकासः, पाठ्यक्रमस्य विकासः इत्यत्र पुनः अवान्तरसोपानानां क्रमम् अनुसृत्य अस्माभिः तस्य निर्माणं करणीयं भवति। अनन्तरं यत्र अस्माभिः पाठ्यक्रमस्य निर्माणं सर्वमपि सज्जीक्रियते तत् कुत्रचित् वेब्सैट् मध्ये स्थापनीयं भवति, कस्यापि संस्थायाः वेब्सैट् वा अथवा LMS इति वयं कथयामः, लर्निङ्ग् मेनेज्मेण्ट् सिस्टम्, तेषां कृते वयं दद्मः, ते ततः अधिगन्तारः तं विषयं प्राप्तुं शक्नुवन्ति। परं तत्र कोर्स् सम्बद्धं स्पष्टं विवरणं दातव्यं भवति, यथा तस्य टार्गेट् ग्रूप्, के पठितुम् शक्नुवन्ति, के अधिगन्तुं शक्नुवन्ति, कथं तत्र पाठ्यक्रमस्य उद्देश्यानि सन्ति, केन क्रमेण गन्तव्यमस्ति, कुत्र कुत्र मूल्याङ्कनार्थम् अवसरः कल्पितः अस्ति, कुत्र कुत्र परीक्षा दातव्या अस्ति, यदि संशयः अस्ति कथं सम्पर्कः, एतत् सर्वमपि विवरणं तत्र स्थापनीयमस्ति। तदपि यः कोर्स् डेवलप् करोति तस्यैव दायित्वं भवति, तेनैव तत् सर्वमपि करणीयं भवति। अनन्तरं पञ्चमं भवति इवाल्युयेशन्, मूल्याङ्कनम्। एकवारं पाठ्यक्रमस्य निर्माणं कृतं तस्य उपयोगः अपि भवेत्, सः तस्य उपयुक्तता अस्ति नास्ति, उपयोगः भवति भवितुमर्हति नास्ति इति आदौ तस्य मूल्याङ्कनं करणीयं भवति। अनन्तरमेव तत् कोर्स् शुड् बि ओपन् टु द लर्नर्स्। एवम् एतेषां पञ्चसोपानानाम् अनुसरणं कृत्वा अस्माभिः कोर्स् कण्टेण्ट् अथवा ई लर्निङ्ग् कण्टेण्ट् अस्माभिः कोर्स् निर्माणं कर्तुं शक्यते। यदा वयं कोर्स् निर्माणं कर्तुम् इच्छामः अथवा इन्स्ट्रक्षनल् डिज़ैन् किमपि स्वीकर्तुम् इच्छामः, तर्हि अस्माकं डिज़ैन्
उद्देश्यम् अनुसृत्य स्यात्। तर्हि अस्माकम् उद्देश्यं किम् अस्ति, विषयस्य अधिगमस्य उद्देश्यं किम् अस्ति इति आदौ अस्माभिः ज्ञातव्यं भवति। अधिकाधिकम् ई कण्टेण्ट् अथवा ई लर्निङ्ग् मेटीरियल् कोर्सेस् ये भवन्ति तेषाम् उद्देश्यं कोग्निटिव् डोमैन् आधारेण एव भवति। प्रायः अधिकाधिकविषयाः तथैव भवन्ति, सो दट् यु केन् गिव् दट् इन् सिङ्क्रनस् आर् असिङ्क्रनस् मोड्। तत्र अस्माकं शिक्षाशास्त्रे ब्लूम्स् टेक्सानमी इति एकः लक्षिताधिगमविशेषाणां विभागः दर्शितः अस्ति। यत्किञ्चित् वयम् अधिगच्छामः तद् त्रिप्रकारक अधिगमः भवति, त्रिप्रकारकपक्षाणाम् उद्देश्यपूर्तिः भवति इति ब्लूम् महोदयेन प्रतिपादितम् अस्ति। दे आर् काग्निटिव् ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः इति। तर्हि तेषां उद्देश्यानाम् आधारेण, उद्देश्यानाम् आदौ निर्धारणं कृत्वा तत्सम्बद्धपाठ्यक्रमस्य रचना एव अस्माभिः कर्तुं शक्यते। अतः आदौ उद्देश्यं स्वीकरणीयं, तदनुसृत्य कण्टेण्ट् किं भवितुम् अर्हति। यदि तत्र सिम्पल् रिसोर्स्, सिम्पल् ई लर्निङ्ग् इति स्वीकुर्मः, केवलं PDFs वा वर्ड् फैल्स् वा अथवा PPTs वा भवितुम् अर्हन्ति, तेषां प्रयोगेन सिम्पल् वीडियोस्, आडियोस् इत्यादि तेषाम् आधारेण वयं पाठ्यक्रमस्य अवबोधनं कर्तुं शक्नुमः। तर्हि तदनुसृत्य तत्र इण्टराक्षन् निमित्तम् अपि अवसरः कल्पनीयः भवति। अतः आदौ उद्देश्यम्, अनन्तरं किं तस्य विषयः, तदनुसृत्य एव अधिगमः भवितुम् अर्हति। अतः वयम् आदौ उद्देश्यानां निर्धारणं कुर्मः। इदम् अयं पाठ्यक्रमः केवलं ज्ञानात्मकपक्षस्य विकासार्थं वा, अथवा भावात्मकपक्षस्य विकासार्थं वा, अथवा मनोगत्यात्मक स्किल् डेवलप्मेण्ट् एतन्निमित्तं वा इति तदनुसृत्य अस्माभिः पाठ्यक्रमस्य निर्माणं करणीयं भवति फार् ई लर्निङ्ग्। सामान्यतया अपि वयं तथैव कुर्मः। तर्हि अत्रापि यतः अत्र नाम सामान्य औपचारिककक्षायाम् अध्यापकः तत्रैव कक्षायामेव भवति, छात्रस्य कुत्रापि संशयः अस्ति चेत् झटिति सः प्रष्टुं शक्नोति। परम् ई लर्निङ्ग् मध्ये समकालीनं सिङ्क्रनस् चेत् समस्या नास्ति, यदि असिङ्क्रनस् अस्ति तर्हि तस्य समस्या यथा न भवेत् तथा अस्माभिः कण्टेण्ट् निर्माणं करणीयं भवति। स्वयं स्वाध्यायः, स्वयम् अधिगमः सरलतया यथा भवितुमर्हति तथा अस्माभिः तत्र निर्माणं, कण्टेण्ट् निर्माणं करणीयं भवति। तर्हि अत्रापि भिन्न मोडल्स् उपलभ्यन्ते ई कण्टेण्ट् निर्माणविषये। यदस्माभिः अधुना पञ्चसोपानानां विषये ज्ञातमस्ति, अनालिसिस्, डिज़ैन्, डेवलप्मेण्ट्, इम्प्लिमेण्टेशन् अण्ड् इवालियेशन् इति। इदम् एडि मोडल् इति उच्यते, सर्वेषामपि प्रथम अक्षराणां मेलनेन तस्य नाम आगच्छति। अनालिसिस् ए भवति, डिज़ैन् डि भवति, डेवलप् डि भवति, इम्प्लिमेण्ट् ऐ भवति, ई इवालियेशन्, सो एडि ADDIE मोडल् इति उच्यते। तर्हि इदं क्रमम् अनुसृत्य वयं तत्र निर्माणं कर्तुं शक्नुमः ई कण्टेण्ट्। अहं शेर् कर्तुं शक्नोमि वा मम स्क्रीन्? मम स्क्रीन् द्रष्टुं शक्नुवन्ति?
भवतां पक्षतः ध्वनिः न श्रूयते। दृश्यते? इदं भवति, इदं भवति एडि मॉडल। तर्हि एनालिसिस, डिजाइन, डेवलप, इम्प्लीमेंट, इवैल्युएट इति एवं रॉबर्ट गैने महोदयः अपि एतादृश इंस्ट्रक्शनल डिजाइन निमित्तं किञ्चित् क्रमं दर्शितवान्। तर्हि सा प्रक्रिया कथं भवेत् इति, एकं तु गेन द अटेंशन ऑफ लर्नर्स, आदौ अधिगन्तॄणाम् अवधानस्य आकर्षणं, संग्रहणं, स्वीकरणम् इति, अनन्तरं तेषां तस्य पाठ्यक्रमस्य यद् उद्देश्यमस्ति तस्य उद्देश्यस्य ज्ञापनम्, इन्फॉर्मिंग लर्नर्स ऑफ द ऑब्जेक्टिव्स, अनन्तरं प्राक्तन अधिगमस्य स्मारणं, पूर्वम् एतत् सम्बद्धं पूर्वं यत्किञ्चित् अधिगतवन्तः तस्य अनुस्मारणम्, अनन्तरं विषयस्य प्रस्तावः, मध्ये तस्य अधिगमार्थं छात्राणां कृते मार्गदर्शनं, एवं ततः तस्य प्राप्तस्य ज्ञानस्य वा प्राप्तस्य ज्ञानस्य पुनः अभिव्यक्तिः यथा स्यात् तथा तस्य कृते प्रेरणादानम्, अनन्तरं यथा छात्र यथा अधिगन्ता प्राप्तस्य ज्ञानस्य प्रयोगं करोति तस्य मूल्याङ्कनं कृत्वा तस्य कृते प्रतिपुष्टिः, एवं तस्य पुनः परीक्षणं, तस्य मूल्याङ्कनं, तस्य पुनः प्राप्तस्य ज्ञानस्य स्थानान्तरणम् इति एतां प्रक्रियाम् अनुसृत्य नवसोपानानि अनुसृत्य अस्माभिः इन्स्ट्रक्षनल् डिज़ैन् कर्तुं शक्यते, येन अधिगन्तारः अत्यन्तं सरलतया तत्र अधिगन्तुं शक्नुवन्ति। तर्हि नवसोपानानां पुनः भागत्रयं सः कृतवान्, एकं प्रिपरेशन्स् फेज इति, इंस्ट्रक्शन प्रैक्टिस फेज, अनन्तरम असेसमेंट एंड ट्रांसफर फेज। तर्हि छात्राणां यद्वयं सामान्य कक्षायां कुर्मः आदौ छात्राणां अधिगमार्थं सिद्धतां कुर्मः, अनन्तरं वी गिव वी टीच अवबोधं कारयामः, अनन्तरं तद् प्राप्तं न वा इति परीक्षणमपि कुर्मः। तथैव अत्रापि इंस्ट्रक्शनल डिजाइन मध्ये अपि अयं त्रिधा दर्शितवान्, the gaining attention, informing learners of the objectives and stimulus recall of prior learning iti siddhata sambandha starah bhavati, antaram vastavika vishayasya prayogah tat sambandha etkinchit praptavan tasya abhivyakti karanartham adhigantuh prerana danam ityadi dvitiya stare, evam tasya mulyankanam tritiya stare iti तरत्रये तस्य विभागं कृत्वा एवं नवसोपानानाम् अनुसरणं कृत्वा अस्माभिः इन्स्ट्रक्षनल् डिज़ैन् कर्तुं शक्यते, नाम विषयस्य तथा उपस्थापनं कर्तुं शक्यते, येन छात्राः अधिगन्तारः सरलतया अधिगन्तुं शक्नुवन्ति। अत्र अधिगमः अपि भिन्नप्रकारकः भवति इति अयं महोदयः उक्तवान्। यद् वयं क्वचित् अस्माकं शास्त्र अधिगमार्थं किञ्चित् प्रयोगं कर्तुं शक्नुमः, दट् इस् कण्डिशन्स् आफ् लर्निङ्ग् गेने महोदयस्य, तत्र अत्यन्तं सरल अधिगमतः अत्यन्तं कठिन अधिगमपर्यन्तं सः क्वचित् भिन्नप्रकारक अधिगमान् दर्शितवान्। तत्र आदौ भवति सिग्नल् लर्निङ्ग्, नाम सङ्केताधिगमः इति, यत्र वयं सङ्केतान् दृष्ट्वा ज्ञातुं शक्नुमः, यथा तत्र रेड् लैट् भवति तर्हि रेड् लैट् स्थगनार्थं सङ्केतः भवति,
तद् पश्यामः वयं क्रियां कुर्मः एवं दट् इस् काल्ड् सिग्नल् लर्निङ्ग्. अनन्तरं द्वितीयं भवति स्टिमुलस् लर्निङ्ग् इति, प्रेरणा अधिगमः इति. यदि प्रश्नं पृच्छति अध्यापकः तर्हि छात्रः उत्तरं ददाति. तर्हि प्रश्नः भवति प्रेरणा, प्रेरणया अभिप्रेतः छात्रः प्रतिक्रियां करोति. दट् इस् स्टिमुलस् रेस्पान्स् लर्निङ्ग्. इदमपि सामान्यतया भवितुम् अर्हति. शब्दः उच्यते तर्हि तस्य अर्थग्रहणम् अथवा क्रिया, गृहे अपि वयं द्रष्टुं शक्नुमः ज्येष्ठाः आह्वानं कुर्वन्ति, आह्वयन्ति, तर्हि छात्रः शृणोति, तत् शिशुः शृणोति, तां क्रियां करोति. अनन्तरं चैनिङ्ग् इति, शृङ्खलादिगमः इति वयं कथयामः, यत्र क्रियाणां शृङ्खला, यथा भोजनप्रक्रिया अस्ति तर्हि तत्र भिन्नाः क्रियाः अन्तर्गच्छन्ति. यथा अस्माभिः तत्र दक्षिणभारते ओदनम् अन्नं वयं खादामः, यथा भवन्तः रोटिकां खादन्ति तथा तस्य प्रक्रिया भिन्ना भवति, अस्माकं भोजनप्रक्रिया भिन्ना भवति. अस्माभिः अन्नम् आदौ स्थापने, भोजनम् इत्यस्य एका शृङ्खला भवति, आदौ अन्नं स्थापनीयम्, अनन्तरं मेलनीयम्, अनन्तरम् एकैकं कबलं स्वीकृत्य मुखे स्थापनं, चर्वणम्, एतत् सर्वमपि मिलित्वा अयं भोजनं करोमि इति वयं कथयामः. सो एतादृश चैनिङ्ग् शृङ्खला अधिगमः अपि भवति. एवं शब्दसाहचर्य अधिगमः, शब्दस्य अर्थः, शब्दस्य नानार्थाः, पर्यायशब्दाः, एवं शब्दसाहचर्य अधिगमः अपि भवितुमर्हति. अनन्तरं डिस्क्रिमिनेशन् लर्निङ्ग्, विभेदीकरण अधिगमः. आड् मेन् औट् इति उच्यते. तर्हि समान पदार्थाः भवन्ति, तत्र एकः भिन्नपदार्थः भवति, तस्य किम् अभिज्ञानम् अधिगन्तुः भवेत्. यथा सर्वमपि रक्तवर्णपदार्थान् वस्तूनि वयं स्थापयामः, तत्र मध्ये एकः हरितवर्णवस्तु भवति, तर्हि अत्र भिन्नं किम् इति यदि वयं पृच्छामः अधिगन्त, तस्य ज्ञानं भवेत् यत् इदं हरितं भिन्नम् अस्ति. दट् इस् विभेदीकरण अधिगमः. एवं कान्सेप्ट् लर्निङ्ग्, प्रत्ययाधिगमः इति उच्यते. तर्हि सम्प्रत्ययानाम् अधिगमः अत्र भवति. एवं तदनन्तरं नियमाधिगमः, रूल् लर्निङ्ग् इति उच्यते. नियमाः, ये सिद्धान्ताः भवन्ति, नियमाः भवन्ति, तेषाम् अधिगमः. तेन अन्तिमं भवति समस्या अधिगमः, समस्यापरिष्कार अधिगमः इति, प्राब्लम् साल्विङ्ग् लर्निङ्ग् इति. वयम् इदं भाषाधिगमे वयं तत्र कर्तुं शक्नुमः, नाम अन्वेतुं शक्नुमः. यथा एकैकः अधिगमः अग्रिम अधिगमस्य पूर्वज्ञानं भवति. उदाहरणार्थं प्राब्लम् साल्विङ्ग् इति अधिगमः अपेक्ष्यते चेत् ततः पूर्वं नियमाधिगमः स्यात्, ततः पूर्वं कान्सेप्ट् सम्प्रत्यधिगमः स्यात् इति एवं क्रमः अस्ति. अतः आदौ सङ्केताधिगमः अस्ति चेदेव प्रेरणाप्रतिक्रिया अधिगमः भवितुमर्हति. एवं द्वितीयम् अस्ति चेदेव शृङ्खलाधिगमः भवितुमर्हति. भाषाशिक्षणसन्दर्भे वयं तत्र एवं वक्तुं शक्नुमः, इति सिग्नल् लर्निङ्ग्, सङ्केताधिगमः नाम वर्णाः, तेषाम् उच्चारणम्. इदानीम् अ इति वयम् उच्चारणं शब्दं वर्णं कथयामः, तस्य उच्चारणं कुर्मः, तर्हि एकः सङ्केतः भवति अ इत्यनेन अयं वर्णः इति. एवं वयं शब्दान् पृच्छामः, तस्य अर्थं छात्रः यदि वक्तुं शक्नोति, दट् विल् बि स्टिमुलस् लर्निङ्ग्. एकं प्रेरणां दद्मः, एकं शब्दं वदामः, तस्य अर्थः छात्र अधिगन्त वक्तुं शक्नोति. अनन्तरं क्रियाः, भिन्नक्रियाः, लेखनक्रिया वा, श्रवणक्रिया वा, पठनक्रिया वा, अत्र भिन्नक्रियाणां समन्वयः भवति. उदाहरणार्थं पठनम् इति यदि वयं स्वीकुर्मः, तर्हि पठने पुस्तकं दृष्ट्वा यदा उच्चैः पठति तर्हि पठनमिति वयं कथयामः सामान्यतया कक्ष्यासु. तर्हि पुस्तकं स्वीकरणीयं, तत् पत्रं द्रष्टव्यं, पत्रे
कुत्र सः परिच्छेदः अस्ति अथवा कुत्र तद्वाक्यम् अस्ति यस्य पठनं करणीयमिति तत् द्रष्टव्यम्। अनन्तरं यथा तत्र वाक्यं भवति तदनुसृत्य उच्चारणं करणीयं। सो दिस् इस् अ प्रोसेस् आफ् चैनिङ्ग् प्रोसेस्, भिन्नाः क्रियाः तत्र अन्तर्गच्छन्ति। एवं लेखनम् इति यदि वयं स्वीकुर्मः तर्हि तत्रापि आदौ हस्तेन अङ्कनी वा लेखनी वा स्वीकरणीया, तत्रापि सम्यक् अङ्गुलीद्वयेन स्वीकरणीयं भवति। तत्र पत्रे यत्र रेखाः भवन्ति तत्र रेखा मध्ये एव तत् स्थापनीयं, यथा तत्र वर्णः अस्ति तदनुसृत्य लेखनं करणीयं। तत्सर्वं मिलित्वा लिखति इति वयं प्रयोगं कुर्मः, लेखनक्रिया इति वयं तत्र प्रयोगं कुर्मः। एवमेव वर्बल् असोसियेशन्, तत्र भवति एकस्मिन् सन्दर्भे सम्बद्धाः भिन्नशब्दाः, यथा इदानीं कक्ष्याप्रकोष्ठः इति कथयामः, तर्हि कक्ष्याप्रकोष्ठसम्बद्धशब्दाः के? श्यामपट्टः भवति, तत्र आसन्दिकाः भवन्ति, उत्पीठिकाः भवन्ति, लेखनी सुधाखण्डः भवति, मार्जनी भवति, सर्वमपि शब्दसाहचर्यम्। एकः शब्दः उच्यते तत् सम्बद्धशब्दानां ग्रहम्। एवम् अस्माभिः तत्र वोकेबुलरी शब्दकोशस्य निर्माणं क्रियते। अनन्तरं डिस्क्रिमिनेटिङ्ग् लर्न् डिस्क्रिमिनेशन् लर्निङ्ग् इत्यत्र भाषाविषये भाषाभागाः भवन्ति खलु, यथा नामशब्दाः, क्रियाशब्दाः, विशेषणशब्दाः, विशेषणपदानि इति, तर्हि तेषां भेदः ज्ञापनीयश्चेत् तादृश अधिगमः, तदर्थम् अयम् अधिगमः उपकरोति। क्रियापदानि तैः तेषु नामपदमपि योजयित्वा अत्र किं भिन्नम् अस्ति, अत्र किं क्रियापदं नास्ति इति वयं पृच्छामः, तर्हि छात्रस्य तथा विज्ञानं भवितुमर्हति यत् हा एतत् त्रयमपि क्रियापदानि, एतानि त्रीणि क्रियापदानि इदं भिन्नम् अस्ति इति। तदनन्तरं सम्प्रत्ययाधिगमः इति, इतः वयं किञ्चित् व्याकरणशास्त्रस्य शास्त्रे अधिगमं तत्र वयं वस्तुतः एतत् सर्वमपि वयं कुर्मः एव अज्ञात्वा, स एव तत् सः तत्र दर्शितवान् नूतनत्वेन। कान्सेप्ट् लर्निङ्ग् प्रत्याधिगमः इत्यत्र वयं प्रत्याहाराणाम् अधिगमं कुर्मः, यथा इक् प्रत्याहारः, अण् प्रत्याहारः, अच् इति वयं, तर्हि अच् इत्यस्य कः अर्थः? दट् इस् ए सम्प्रत्ययः, प्रत्याहारः इति वयं कथयामः। अच् इस् अ कान्सेप्ट्, तर्हि तत्र एते वर्णाः अन्तर्गच्छन्ति इति तादृश अधिगमः। अनेन आधारेण एव अस्माभिः किं व्याकरणसूत्राणाम् अध्ययनं क्रियते। सूत्राणाम् अध्ययनं वा सूत्राणाम् अवगमनं वा अपेक्ष्यते चेत् आदौ प्रत्याहाराणाम् अधिगमः अपेक्ष्यते। तर्हि कान्सेप्ट् वयं तथा स्वीकुर्मः, सम्प्रत्ययानां प्रत्याहाराणाम् अधिगमं कुर्मः, तेन आधारेण नियमाधिगमं कुर्मः, दट् इस् रूल् लर्निङ्ग्। इको यणचि, तर्हि इक् नाम किं भवति, यण् नाम किं भवति, अच् नाम किं भवति इति आदौ कान्सेप्ट् तत्र अस्ति चेत् इको यणचि इति सूत्रस्य अर्थः ज्ञातुं शक्यते। एवं नियमस्य अधिगममपि वयं कुर्मः। नियमानाम् आधारेण एव उदाहरणे कस्य सूत्रस्य प्रवृत्तिः, किं सूत्रम् अत्र प्रवर्तितव्यम् इत्यादि समस्यापरिष्कारं नाम रूपप्रक्रिया प्रक्रियां वयं दर्शयितुं शक्नुमः। तदेव प्राब्लम् साल्विङ्ग् इति अयम् उक्तवान्, अस्माभिः उदाहरणं प्रत्युदाहरणम् इति सः क्रमः अस्माभिः अनुसर्य। एवम् एतादृश लर्निङ्ग् कण्डिशन्स् आधारीकृत्य अस्माभिः ई कण्टेण्ट् डेवलप् कर्तुं शक्यते, यत्र शास्त्रविषयकं वा सामान्यविषयकं यत्किञ्चिदपि यं कमपि विषयं स्वीकृत्य अस्माभिः संस्कृतज्ञैः अपि तत्र ई कण्टेण्ट् निर्माणं कर्तुं शक्यते। ई अधिगमार्थम् अधिगन्तारम् अधिगन्तॄणां कृते प्रेरणाम् अपि अस्माभिः दातुं शक्यते। तर्हि प्रायः मया यद् पाठनीयमस्ति, यद् न यद् वक्तव्यमस्ति तद् उक्तमस्ति, यद् मया ज्ञातं तद् केवलं भवतां पुरतः उपस्थापयामि इति ज्ञायम्। किमपि प्रष्टव्यमस्ति चेत् प्रष्टुं शक्नुवन्ति, यथामति अहम् उत्तरं दातुं
प्रयासं करोमि। हेलो हेलो ध्वनि आ रही है मैम, ध्वनि अस्माकं आचार्याः वर्तन्ते कादम्बिनी मैडम वस्तुतः अनेन व्याख्यानेन वयं सर्वे उपकृताः ध्वनियन्त्रे किञ्चित् समस्या अस्ति तो महोदयानां महोदयानां व्याख्यानेन वयं सर्वेपि उपकृताः तत्र ब्लेंडेड लर्निंग विषये भवती सम्यक् प्रकारेण प्रतिपादितवती कथं अधिगमो नाम व्यवहारे परिवर्तनं अधिगमस्य विषये यथा अहमपि शिक्षा शास्त्रस्य छात्रः अस्मि अतः भवतामेव छात्रः तो रॉबर्ट गेने महोदयस्य अष्टविधं अधिगम सिद्धांतं भवत्याः सम्यक् रूपेण विशदीकृतः वस्तुतः इदमपि अस्माकं सौभाग्यम् अस्ति यत् शिक्षा शास्त्रे कथं शिक्षण क्षेत्रे कथं यंत्राणां उपयोगः भवति तर्हि सिडनी एल प्रेसे ओहियो विश्वविद्यालयस्य महान्तः वैज्ञानिकः आसीत् तेन प्रोग्राम्ड लर्निंग इति बी एफ स्किनर सम्यक् रूपेण अस्य प्रतिपादनं कृतवान् तु अभिगमित अधिगमः अभिगमित अनुदेशनं तद् आधारीकृत्य कथं साम्प्रतं शिक्षणव्यवस्था प्रवर्तते कथं मूक्स इत्यत्र तस्यैव सिद्धान्तस्य अनुप्रयोगः दृश्यते इति वस्तुतः अस्माकं मोदस्य विषये भवती एव सम्यक् रूपेण अस्य प्रतिपादनं कृतवती इतः पूर्वं यावन्तः व्याख्यातारः आगताः ते मूक्स् मध्ये सम्यक् प्रतिपादनं कृतवन्तः परं कथम् अस्य उत्पत्तिः अस्माकं के सिद्धान्ताः वर्तन्ते अस्माकं शास्त्रेषु तेषां सिद्धान्तानां यत् स्वरूपं भवत्या प्रकटीकृतं वस्तुतः तत् अस्माकं कृते लाभदायकं भविष्यति अभविष्यत् भवत्याः ई लर्निङ्ग् मध्ये पुनः ADDIE मॉडल अपि सम्यक् रूपेण अत्र प्रस्तुतं महोदय अहम् अस्मिन् अवसरे भवत्याः व्याख्यानाय स्वकीयं हार्दं यत्किमपि अभिव्यनज्मि भवत्याः व्याख्यानं श्रावं श्रावं नितरां वयं मोदामहे अहं कार्तज्ञपुरस्सरं भवत्याः चरणकमलयोः भूयो भूयः प्रणामान् वितीर्य अद्य कार्यक्रमस्य या अध्यक्षभूता वर्तते मातृशक्तिरूपा वर्तते साहित्यविभागस्य विभागाध्यक्षचरा वर्तन्ते एषापि सर्वदा संस्कृतस्य विषये चिन्तयति स्वप्नेपि संस्कृतमेव पश्यन्ति यदा महोदया स्वप्नं पश्यति तदापि संस्कृतविषये
एव चिन्तनं प्रवर्तते अस्याः महोदयायाः अतः अहम् एताः निवेदयामि अध्यक्षोद्बोधनाय आचार्य सुनीतावर्या महोदयाम् वागर्थाविव संप्रिक्तौ वागर्थ प्रतिपत्ते जगतः पितरौ वंदे पार्वती परमेश्वरौ जगतः पितरौ वंदे पार्वती परमेश्वरौ परम आदरणीयाः अस्माकं विश्वविद्यालयस्य कुलपतिचरणाः प्रोफेसर रामसेवक दुबे महाभागाः यद्यपि इदानीं प्रत्यक्षः न सन्ति तथापि संरक्षक रूपेण प्रत्यक्षः एव अत्र उपस्थिताः अस्माकं वेद विभागस्य आचार्याः शंभुकुमार झा वर्यः कार्यपरिषद सदस्याः डॉक्टर कैलाश चंद्र शर्मा ज्योतिष विभागस्य विभागाध्यक्षचराः वेद विभागस्य आचार्याः डॉक्टर कोश्मने वर्याः मंत्र प्रतिष्ठानस्य निदेशकचराः डॉक्टर कुलपति कुलदीप किम पर्याय प्रतिवेति कुलदीप भविता कुलदीप पालावत महाभागाः शिक्षा विभागस्य आचार्याः इदानीं संचालन कार्यं कुर्वन्ति अस्माकं अस्य सुष्ठु रीतया संपाद्यमानस्य अस्य कार्यक्रमस्य संयोजकाः डॉक्टर शशि कुमार शर्मा व्याकरण विभागस्य आचार्याः सहसंयोजकाः व्याकरण विभागस्य एव डॉक्टर दयाराम दास महाभागाः अन्ये च ये अनुपस्थिता अपि समुपस्थिताः ते सर्वे ऑनलाइन रूपेण अपि केचन अत्र योजितवन्तः अस्माभिः अन्ये शोधार्थिनः छात्रः छात्राश्च अद्य अतीव प्रसन्नतायाः विषयो वर्तते यद्यस्माकं संकाय विकास कार्यक्रमस्य षष्ठः दिवसः वर्तते श्वः अस्य सम्पूर्तिः भविष्यति तर्हि प्रसन्नतायाः विषये निर्विघ्नरूपेण एतत् कार्यं सम्पद्यमानः अस्ति पुनश्च अस्य विश्वविद्यालये अस्मिन् विश्वविद्यालये एषः कार्यक्रमः समायोजितः संयोजकैः एषः कार्यक्रमः वस्तुतः पूर्णरूपेण सुनियोजितः सप्तदिवसात्मकः कार्यक्रमः इदानीं भवत्याः यत् व्याख्यानम् अस्माभिः श्रूयते ऑनलाइन माध्यमेन एतदपि सुनियोजितं सुष्ठुरीत्या शास्त्र परंपरां समावलम्ब्य भवती अत्र व्याख्यानं अस्मभ्यं प्रदत्तवती भवत्याः आभारं प्रदर्शयामि धन्यवादः अन्यच्च भवती स्वकीय व्याख्याने ई लर्निंग इत्यस्मिन् विषये अस्मान् बोधितवती ई लर्निंग इत्यस्मिन् एव ई कंटेंट इति विषयः अपि आगच्छति तत्र ई लर्निंग ई कंटेंट इति विषयम् अधिक विषयम् अवलम्ब्य भवती चर्चां कृतवती तत्र अधिगम अवबोधन विकास विषये अधिगमस्य लाभः कथं भवति समस्याः समस्यानां परिष्कारः कथं जायते उपयोग विषये उपस्थापनम् अपि भवती सम्यक् रूपेण कृतवती भवती उक्तवती च
यह अधिगंतारः भिन्न भिन्न स्थानेषु भवन्ति निर्दिष्ट समये ये पठितुं न शक्नुवन्ति तेषां कृते ऑनलाइन माध्यमेन एतत् सर्वं निर्दिष्ट समये वा न प्राप्नुवन्ति ये छात्राः ते यदा कदा अपि पठितुं शक्नुवन्ति छात्र केन्द्रितं कंटेंट विषये अपि भवति उक्तवती यत् छात्र केन्द्रितं कंटेंट भवति चेत् अधिगमः सारल्येन भवति एतत् अतीव समीचीनम् अंतः क्रियाधारितः अधिगमः गुणवत्तापूर्ण अधिगमः अधिगमस्य प्रकाराणि सामूहिकः व्यक्तिको अपि एतत् सर्वं भवति विस्तृत रूपेण अस्मान् अत्र बोधितवती अत्र अहम् वक्तुम् इच्छामि यत् यूजीसी द्वारा ई कंटेंट डेवलपमेंट इति योजना प्रचाल्यते यूजीसी तत्र वित्तीय सहयोगम तथा च तकनीकी सहयोगम अपि ददाति तर्हि ई सामग्री विकास माध्यमेन वयं कथं कंटेंट निर्माणं कर्तुं शक्नुमः तत्र भवती पंच सोपानानि अपि उक्तवती ते विश्लेषणं डिजाइन विकास मूल्यांकनं कार्यान्वयनं परीक्षणं च अत्र अहम् एका वार्ता वा मम विचारः अत्र अहं संयोजयामि यत् संस्कृतज्ञानां कृते इदानीम् आधुनिक समये आवश्यकम् अस्ति यत् वयं डिजिटल मार्केटिंग कुर्मः तर्हि डिजिटल मार्केटिंग विषये किं किम् अस्माभिः ध्यातव्यानि कथम् अस्माकं क्वालिटी कंटेंट भवेत् तर्हि एकं तु अस्माकं कंटेंट प्रामाणिकं भवेत् प्रासंगिकं भवेत् पुनश्च उपयोगी भवेत् अन्यच्च शॉर्ट रूपेण वयं संक्षेप रूपेण वयं वक्तुं शक्नुमः यत् AIS के तर्हि ए इत्युक्ते अटेंशन अपि भवेत् पुनश्च आई इन्फॉर्मेशन भवेत् एस सॉल्यूशन भवेत् अंतिमः नॉलेज भवेत् तर्हि सोपान चतुष्टयम् क्वालिटी कंटेंट मध्ये परम आवश्यकम् अटेंशन इन्फॉर्मेशन सॉल्यूशन नॉलेज धन्यवादः मम कृते एषः अवसर प्रदानाय अहम् संयोजकेभ्यः आभारं प्रकटयामि और अन्ये च ये श्रुतवन्तः धैर्यपूर्वकेण तेषां कृते अपि अहम् धन्यवादं वितीर्यामि नमः मह्यम् अमुम् अवसरं कल्पितवन्तः रामानन्दाचार्य विश्वविद्यालयस्य कुलपतयः एवं FTP आयोजकाः अन्ये आचार्याः तेभ्यः सर्वेभ्यः मम धन्यवादाः भूयिशः धन्यवादाः महोदयाभ्यः यथा भवत्याः व्याख्यानेन अस्माभिः अधिगतं यत् बोधस्तरस्य शिक्षणात् पूर्वं बोधस्तरः अपेक्षते पुनः तदपेक्षया स्मृतिस्तरस्य अपेक्षा भवति यथा रोबर्ट गेने महोदयेन उन्नतमे स्तरे समस्या समाधानम् इति अधिगमस्य उन्नतमं सोपानं पादर्शी अस्माकं यायाः समस्याः आसन् तासां समेषां समस्यानां समाधानं भवत्या विहितम् अतः वयं सर्वेपि इदानीम् अधिगन्तारः अयं शब्दः भवत्याः व्याख्याने भूरिशः श्रुतम् अस्माभिः
वस्तुतः लर्निंग लर्नर एव अपेक्षते खलु यदि लर्नर नास्ति तर्हि कस्मै शिक्षणम् अतः अधिगन्ता वर्तते अधिगन्तॄणां यदि अवबोधः भवति तर्हि अस्माकं शिक्षणं सफलं तन्निमित्तम् अस्माकं साहित्ये अस्माकं शिक्षाशास्त्रे यानि यानि तत्त्वानि अत्र उपस्थापितानि वर्तन्ते तानि सर्वाणि तत्त्वानि सर्वेषां तत्त्वानां भवति निकषरूपा वर्तते कसोटि वर्तते द पैरामीटर ऑफ एजुकेशन सो वयं सर्वेपि धन्याः इदानीं भवत्याः औपचारिकं धन्यवादं व्याहर्तुम् अहं निवेदयामि वेद विभागस्य वेद मनीषिणः मूर्धन्य विद्वांसः इमे वर्तन्ते अस्माकं नारायण होस्मने वर्याः एते प्रार्थ्यन्ते औपचारिकं धन्यवादं व्याहर्तुम् सर्वचैतन्यरूपान्ताम् आद्यां विद्यां च धीमहि बुद्धियानः प्रचोदयात् परमसम्माननीयान् अस्मत् जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालयस्य संस्थापकान् भगवतां श्री रामानन्द जगद्गुरु नारायणदासमहाराजान् संस्मृत्य तथा च वर्तमानान् जगत् विश्वविद्या अस्माकं विश्वविद्यालयस्य कुलपतिं प्रोफेसर रामसेवक दुबे महोदयानपि संस्मृत्य अद्यतन कार्यक्रमस्य संकाय विकास कार्यक्रमस्य षष्ठ दिवसे द्वादशतमस्य सत्रस्य अध्यक्षं वहतां प्रोफेसर स्नेहलता साहित्य विभाग अध्यक्ष चरान स्नेहलता शर्मान् अभिनन्दयामि येन अध्यक्षेण वयम् उपकृतवन्तः एताः अतः तान् अमूल्य भाषणेन अस्मान् उपकृतवन्तः अतः तान् अभिनन्दयामि धन्यवादान् आदौ समर्पयामि एवञ्च अस्य सत्रस्य विशिष्ट कार्यक्रमस्य व्याख्यातॄन् अस्मत् गुरुचरणानां प्रोफेसर रामकृष्णमाचार्यगुरुजनानां एवम् अस्माकम् अतीव संस्मरणं तेषां भवति यतोहि पुनः पुनः एतत् प्रातस्मरणीया एव सन्ति अत्र उपविष्टेषु आचार्येषु प्रोफेसर स्नेहलता शर्मा एवञ्च अस्माकं मित्रं कैलासचन्द्रशर्माणः कैलासशर्माणः एवञ्च शम्भुकुमार झा महोदयः अहमपि तैरेव नियुक्ताः वयम् अतः अतीव वयं सौभाग्यवन्तः एवम् अनेन अधुना तु अत्र भवतां भवतीनां दर्शनं प्रथमतः एव कुर्वन्तः स्मः वयम् एवञ्च भवतां भवतीनां अत्युपकृतं भाषणेन प्रवचनेन येन वैद्युतीय निगमः अधिगमः एवञ्च प्रोब्लम् साल्विङ्ग् एव सिङ्क्रोनस् लर्निङ्ग् असिङ्क्रोनस् लर्निङ्ग् इत्यादि सिस्टमेटिकल् डिसैनिङ्ग् आफ् एप्लिकेशन् इत्यादि विषयेषु भवद्भिः अतीव हृदयस्पर्शि प्रवचनं भवद्भिः दत्तम् इति कृत्वा सर्वतः भवतीनां कृते वयम् अतीव धन्याः एवञ्च पुनः पुनः भवतीम् अभिनन्दयामि धन्यवादान् समुस्मरामि धन्यवादान् समर्पयामि एवञ्च अस्माकं कार्यक्रमस्य संयोजकाः एवञ्च शशिकुमारशर्माणः एवञ्च सहसंयोजकाः दयारामदासमहोदयः एवञ्च उपविष्टाः सर्वेपि धन्यवादाः इति उक्त्वा अस्माकं वाणीम् उपसंहरामि सर्वेभ्यः धन्यवादाः सञ्चालकेभ्यः कुलदीपपालावतमहोदयानामपि